ॐ श्री परमात्मने नमः। अथ द्वितीयोऽध्यायः सांख्ययोगः। वेदा विनाशिनं नित्यं य एनमजमव्ययम्, कथं सपुरुषः पार्थ कं घातयति हन्तिकम्। वासांसि जीर्णानि यथा विहाय, नवानि गृह्णाति नरोपराणि, तथा शरीराणि विहाय जीर्णानि अन्यानि संयाति नवानि देहि। नैनं छिन्दन्ति शस्त्राणि, नैनं दहति पावकः, न चैनं क्लेदयन्त्यापो, न शोषयति मारुतः। अच्छेद्योयमदाह्योयम्, अक्लेद्यो शोष्य एव च, नित्यः सर्वगतस्थाणुः, अचलोयं सनातनः, अच्छेद्योयमदाह्योयम्, अक्लेद्यो शोष्य एव च, नित्यः सर्वगतस्थाणुः, अचलोयं सनातनः, अच्छेद्यः cannot be cut, अयम् दिस् अदाह्यः cannot be burnt, अयम् दिस् अक्लेद्यः cannot be wetted, अशोष्यः cannot be dried, एव indeed च and नित्यः changeless or everlasting, सर्वगतः all pervading, स्थाणुः unalterable or unmoving, अचलः immutable or immovable, अयम् this सनातनः eternal। अव्यक्तोयमचिन्त्योयम्, अविकार्योयमुच्यते, तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि। अव्यक्तोयमचिन्त्योयम्, अविकार्योयमुच्यते,
तस्मादेवं विदित्वैनम्। नानुशोचितुमर्हसि अव्यक्तः अनमैनिफेस्टेड अयम् दिस अचिंत्यः इनकंसीवेबल अयम् दिस अविकार्यः अनचेंजेबल अयम् दिस उच्यते इज सेड तस्मात् देयरफॉर एवं दस विदित्वा हैविंग नोन एनम् दिस न नॉट अनुशोचितुम् टू लैमेंट अर्हसि यू डिजर्व। अथ चैनम् नित्यजातम् नित्यं वा मन्यसे मृतम् तथापि त्वं महाबाहो नैनं शोचितुमर्हसि अथ चैनं नित्यजातम् नित्यं वा मन्यसे मृतम् तथापि त्वं महाबाहो नैनं शोचितुमर्हसि अथ बट इफ च एंड एनम दिस नित्यजातम् ऑलवेज बॉर्न नित्यम कॉन्स्टेंटली वा ईदर मन्यसे यू थिंक मृतम डेड तथापि इवन देन त्वम यू महाबाहो ओ माइटी आर्म्ड वन अर्जुन न नॉट एनम अबाउट दिस शोचितुम टू लैमेंट अर्हसि यू डिजर्व। One cannot describe the nature of the ocean to someone who has not even seen it. Likewise, Atman is indescribable and cannot be perceived. It is all-pervading, stable, and eternal. Since the Atman is immortal, Shri Krishna urges Arjuna not to grieve over the likely death and bloodshed on the battlefield. This self cannot be cut, burnt, wetted, or cannot dried. It is everlasting, all-pervading, unmoving, immutable, and eternal. This is said to be unmanifested, inconceivable, and unchangeable. Having known this, you should not lament for the body. But if you think that this is always born and dies constantly, even then you should not lament about this, O mighty armed one Arjuna. Acchedyoyamadahyoyam akledyoshoshyayevacha नित्यः सर्वगतस्थाणुः अचलोयं सनातनः।
छेद्योयमदाह्योयम् अक्लेद्योशोष्येव च नित्यसर्वगतस्थाणुः अचलोयम् सनातनः। अव्यक्तोयमचिन्त्योयम् अविकार्योयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि। अव्यक्तोयमचिन्त्योयम् अविकार्योयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि। अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैनं शोचितुमर्हसि। अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैनं शोचितुमर्हसि।